हरिः ओं श्रीगुरुभ्यो नमः महापेरियवा शरणं सुन्दरकाण्डं प्रथमः सर्गः समुद्रलङ्घनं वर्सेस् 211 to 215 तद्रूपमतिसंक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः स चारुनानाविधरूपधारी परं समासाद्य समुद्रतीरम् परैरशक्यः प्रतिपन्नरूपः समीक्षितात्मा समवेक्षितार्थः ततः सलम्बस्य गिरेः समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाद्रिकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरम् समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नि कपिस्तु तस्मिन्निपपात पर्वते विधूय रूपं व्यथयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्मिमालिनम् निपत्य तीरे च महोदधेस्तदा ददर्श लङ्काममरावतीमिव। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे समुद्रलङ्घनं नाम प्रथमः सर्गः सम्पूर्णः। सर्वं कृष्णार्पणम्।